मूर्तिः ओम उद्दीप्य सजातवेदो भक्तन्निर्वृतिं मम पशोगुष्यमख्यपापहजीवनं च दिशो दश ओम मूर्धानं दिवारदिं पृथिव्या वै स्वानुरमृताय जातमग्निं कविगुं सम्राटमतिथिं जनानामासन्नापात्रं जनयन्त देवाः ओम मानो हिगुंसी जातवेदोगामस्वं पुरुषं जगत् अभिप्रदज्ञागहि श्रिया मा परिपादया उद्दीप्य सुजातवेदो भग्नन्निर्वृतिं मम अशोकक्षमक्षमापहजीवनं च दिशो दश श्रियस्कान्दाय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् मङ्गलाशासनवरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम् Hello. Hello. Om Ajam Muhurtastu Muhurtastu Om Namasadade Namasadadaspalaye Namasakenam Puroganam Chakshushe Namadive Namah Pruthivyai Sapradadabham Me Gopaya एतदभ्या सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासदा सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारं कुर्यात् स्वामिनः अशेषेः हे परिषद भवत्पादमूले मया समर्पिताम् इमां सौवर्णीं दक्षिणां यत्किञ्चिदपि यथोक्तदक्षिणामिव स्वीकृत्य अत्रोपविष्टानां एतेषां भगवद्भागवताचार्याणां सन्निधौ विज्ञापनं मया क्रियते क्रियमाणं विज्ञापनम् अवधानेन श्रूयते अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य अपारकारुण्यदौशील्यवात्सल्य औदार्य ऐश्वर्यसौन्दर्यमहोदये श्रियपदेः जगत्कुटुम्बिनः जगत्रक्षणार्थं निलयावतीर्णस्य श्री वेङ्कटेश्वरस्वामिन् कृपया सजमानस्याः
निरदिनाभिवृद्ध्यर्थं श्री इजेभि कार्यालये युगादि नाम संवत्सरे नूतन युगादि संवत्सरे श्री सुदर्शन हवनं कर्तुं योग्यता सिद्धिरस्तु अनुगृह्णन्तु भवन्तः योग्यता सिद्धिरस्तु ओम देवीं वाचमजनयन्त देवास्तां विश्वरूपा वचमा वदन्ते साना मन्दे समोर्जन्तुहानाधेन वागस्मार्पतुस्तुदयितु अयं मुहूर्तस्तु मुहूर्तोऽस्तु शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य व्रतवट्राद्याः पारिषद्याः परश्रितं विघ्नं निघ्नं सततं विश्वक्सेनन्तमाश्रये तदेव अग्निं सुचिनन्ददेव ताराबलं चन्द्रबलं ददेव विद्याबलं दैवबलं ददेव लक्ष्मीपदे ते घृगं स्मरामि यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवाणीतिर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमयं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्त्वा भगवान् मङ्गलायतना हरिः लाभस्तेषां जयस्तेषां गुणस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीभुवनीलासमेत श्रीवेङ्कटेश्वरस्वामिने नमः श्रीवदनन्दगरुड विश्वक्सेनादिभक्तपरिवारेभ्यो नमः चण्डादिद्वारपालकेभ्यो नमः श्रीकेशवाचनुंसमूर्तिभ्यो नमः श्रीपराङ्कुशपरकालयामृतवादपूर्वाचार्येभ्यो नमः सर्वेभ्यो श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारं कुर्यात् दर्भेश्वासीनो दर्भान् धारयमानः पवित्रपाणिः प्राणानायम्या पृथिव्याः मेरोः पृष्ठऋचिः कूर्मो देवता सुतञ्चन्दः आसने विनियोगः अनन्तासनाय नमः प्रणवस्य परब्रह्मऋचिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः हस्तं प्रक्षाल्य ओम आचम्याच्युताय नमः ओम अनन्ताय नमः ओम गोविन्दाय नमः पुनः हस्तं प्रक्षाल्य श्री गोविंद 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 श्री महाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरो